प्रथमः एकांशः ततः प्रविशति शकुन्तला सख्यौ गौतमी च सख्यौ शकुन्तलायाः पुष्पादिभिः अङ्गारादिभिः अभिनयेन शृङ्गारं कुरुतः सख्यौ हला शकुन्तले अवसितमण्डना आसि परिधत्स्व क्षोमयुगलं शकुन्तला उत्थाय परिधत्ते ततः प्रविशति कश्यपः गौतमी जाते एष आनन्दपरिवाहिन्या दृष्ट्या वीक्षमाणः गुरुः उपस्थितः आचारं तावत् प्रतिपद्यश्व शकुन्तला सलज्जं तात् वन्दे कण्वः वत्से भर्तुः भौमता भव सम्राजं सुतम् आप्नुहि गौतमी भगवन् वरः खलु एषः न आशिः कण्वः वत्से इतः अग्निं प्रदक्षिणीकुरुष्व एते वह्न्यः दुरितम् अपघ्नन्तः त्वामपावयन्तु प्रतिष्ठस्व इदानीं सदृष्टिक्षेपं क्व ते शारङ्गरवमिश्रः शारङ्गरवः अन्ये च शिष्यः प्रविशन्ति शिष्यः भगवन् इमे स्मः शारङ्गरवः इत इतो भवति सर्वे परिक्रामन्ति कण्वः भोः तपोवनतरवः या शकुन्तला युष्मासु अपि तेषु जलं न पीतवती प्रियमण्डनापि भवतां स्नेहेन पल्लवानि न आदत्तवती सा एव इयं पतिगृहं याति सर्वैः अनुज्ञायताम् द्वितीयः एकांशः कोकिलरवं सूचयित्वा कण्वः कोकिलस्वरेण वृक्षैः अनुमतिः प्रदत्ता शकुन्तला आशं पदं परित्यजन्त्यः मे चरणौ दुःखेन पुरतः प्रवर्तेते प्रियं वद न केवलं तपोवनविरहकातरा सखी एव त्वया उपस्थितवियोगस्य तपोवनस्य अपि तावत् समवस्था दृश्यते पश्य उद्गलितदर्भकवला मृग्यः परित्यक्तनर्तनामयूरः अपसृतपाण्डुपत्रा मुच्यन्त्यश्रूणीव लतः शकुन्तला तात् लताभगिनीं वनज्योत्स्नाम् आमन्त्रयिष्ये वनज्योत्स्ने प्रत्यालिङ्गमामशाखाबाहुभिः अद्य प्रभृति दूरपरिवर्तिनी भविष्यामि हला अनुसूये एषा द्वयोरयुवयोः ननु हस्ते निक्षिप्ता सख्यौ अयं जनः कस्य हस्ते समर्पितः कण्वः अनसूये अलं रुदित्वा ननु भवतीभ्याम् एव स्थिरीकर्तव्या शकुन्तला शकुन्तला गतिभङ्गं रूपयित्वा आत्मगतं को नु खल्वेष मे वस्त्रे सज्जते कण्वः अयं ते पुत्र इव वर्धितः मृगः शकुन्तला शकुन्तला वत्स इदानीं मया विरहितं त्वां तातः चिन्तयिष्यति निवर्तस्व तावत् रुदति प्रस्थानं करोति तृतीयः एकांशः कण्वः वत्से अलं रुदितेन स्थिरा भव इतः पन्थानम् आलोकय अस्मिन्नतोन्नतमार्गे ते पदानि विष्मी भवन्ति शारङ्गरवः भगवन् ओदकान्तं स्निग्धो जनोऽनुगन्तव्य इति श्रूयते तदिदं सरस्तीरम् अत्र सन्दिश्य प्रतिगन्तुम् अर्हति भवान् कण्वः शकुन्तले त्वं गुरून् शुश्रूषस्व परिजनेषु बाहुल्येन उदारा भव समृद्धिषु अगर्विता भव एवम् आचरन्त्यः युवतयः गृहिणीपदं यान्ति गौतमी जाते एतत् खलु सर्वम् अवधारय शकुन्तला तात् कथम् उन्मूलिता चन्दनलतेव देशान्तरे जीवितं धारयिष्यामि पादयोः पतति गौतमी जाते परिहीयते गमनवेला निवर्तय पितरं कण्वः वत्से उपरुध्यते तपोनुष्ठानं शकुन्तला तात् मा अतिमात्रं मम कृते उत्कण्ठस्व रोदिति कण्वः यदिच्छामि ते तदस्तु गच्छ शिवास्ते सन्तु पन्थानः सर्वे निष्क्रान्तः।